कोणैः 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 अर्णैः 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 सरोजैः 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 अपि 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 कपिशगुणैः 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 षड्भिः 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 उद्भिन्नशोभे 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 श्रीवाणी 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 पूर्विकाभिः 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 दधति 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 विलसतः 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 शक्तिभिः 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 केशवादीन् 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 तार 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 अन्ते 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 भूपुर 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 आदौ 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 रथचरण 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 गदा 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 शार्ङ्ग शाङ्ग शाङ्ग खड्ग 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 अंकित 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 आशे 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 यन्त्रे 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 तन्त्र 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 उदिते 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 वह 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 स्फुरतु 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 कृतपदं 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 लक्ष्म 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 लक्ष्मी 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 सखस्य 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 कोणैरर्णैः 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 सरोजैः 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 कोणैरर्णैः सरोजैरपि कोणैरर्णैः सरोजैरपि कोणैरर्णैः सरोजैरपि कपिशगुणैः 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 षड्भिः कपिशगुणैः षड्भिः कपिशगुणैः षड्भिः उद्भिन्नशोभे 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 कपिशगुणैः षड्भिरुद्भिन्नशोभे कपिशगुणैः षड्भिरुद्भिन्नशोभे कपिशगुणैः षड्भिरुद्भिन्नशोभे श्रीवाणी पूर्विकाभिः श्रीवाणी पूर्विकाभिः श्रीवाणी पूर्विकाभिः दधति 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 विलसतः शक्तिभिः विलसतः शक्तिभिः विलसतः शक्तिभिः केशवादीन् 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 तारान्ते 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 भूपुरादौ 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 रथचरणगदा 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 शार्ङ्गखड्गाङ्किताशे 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 यन्त्रे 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 तन्त्रोदिते वः तन्त्रोदिते वः तन्त्रोदिते वः स्फुरतु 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 कृतपदं कृतपदं। कृतपदम्। लक्ष्मलक्ष्मीसखस्य। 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 कोणैरर्णैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे। कोणैरर्णैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे। कोणैरर्णैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे। श्रीवाणी पूर्विकाभिः दधति विलसतः शक्तिभिः केशवादीन्। श्रीवाणी पूर्विकाभिः दधति विलसत् शक्तिभिः केशवादीन्। श्रीवाणी पूर्विकाभिः दधति विलसत् शक्तिभिः केशवादीन्। तारान्ते भूपुरादौ रथचरणगदा शार्ङ्गखड्गाङ्किताशे। तारान्ते भूपुरादौ रथचरणगदा शार्ङ्गखड्गाङ्किताशे। तारान्ते भूपुरादौ रथचरणगदा शार्ङ्गखड्गाङ्किताशे। यन्त्रे तन्त्रोदिते वः स्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य। यन्त्रे तन्त्रोदिते वः स्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य। यन्त्रे तन्त्रोदिते वः स्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य। कोणैरर्णैः सरोजैरपि कपिशगुणैः षड्भिरुद्भिन्नशोभे। श्रीवाणी पूर्विकाभिः दधति विलसतः शक्तिभिः केशवादीन्। तारान्ते भूपुरादौ रथचरणगदा शार्ङ्गखड्गाङ्किताशे। यन्त्रे तन्त्रोदिते वः स्फुरतु कृतपदं लक्ष्मलक्ष्मीसखस्य।